అందరికి నమస్కారం అండి నా పేరు సుజాత నా ఛానల్ పేరు పార్వతీ ఛానల్ భవానీ అష్టకం సమస్త కోరికలను నెరవేర్చే శ్లోకం నోత నా బంధుర్న ధాత న పుత్రో న విద్య నృత్యో నర్త నీ గతిస్త్వం త్వమేకా భవానీ भवद्भावपारे महादुःख भीरु पपातः प्रकामि प्रलोभि प्रमत्तः कुसंसारपासा प्रबद्धः सदाहम् गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि धानम् न चा ध्यानयोगम् न जानामि तन्त्रं न चा स्तोत्रमन्त्रम् न जानामि पूजं न चान्यासयोगं गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर्गतिस्त्वं गतिस्त्वं त्वमेका भवानी कुकर्मी कुसङ्घी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः कुर्दिष्टिः कुवाक्या प्रबन्धः सदा गतिस्त्वं गतिस्त्वं त्वमेका भवानी प्रजेशं रमेशं महेशं सुरेशं दिनेशं निषीधेश्वरं वा कदाचित् न जानामि चान्यत्सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी अनाथो दरिद्रो महाक्षी न दीनः सदा जक्तः विपत्तो प्रविष्टः प्रनष्टः सदाहम् गतिस्त्वम् गतिस्त्वम् त्वमेका भवानिम् इति श्रीभवान्यष्टकम् समाप्तम् श्रीमात्रे नमः